ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्त नपुंसकलिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अष्टमः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तत्र अष्टमे अस्मिन् पाठे चकारान्तेषु शब्देषु गो अञ्च इति शब्दमादाय अथवा गवाञ्च इति शब्दमादाय गवाञ्च वा गवाच वा गवाञ्च गवाच नाम तदेव नलोप पाक्षिकस्य नलोपस्य व्यवस्थया, पाक्षिकं तु न, परन्तु एकत्र निषेधः भवति, एकत्र प्रवृत्तिः भवति। अनिदितां हलोपतः ङिति इत्यनेन प्रवृत्तिः, नाञ्चेः पूजायाम् इत्यनेन तस्य नलोपस्य पूजार्थे निषेधः। अतः तदङ्गत्वेन गवाक्शब्दस्य रूपाणि क्लीबेऽर्चागतिभेदतः असन्ध्यवन् पूर्वरूपैर्नवाधिकशतं मतम् इति श्लोकः अस्माभिः पठ्यमानः वर्तते। किञ्च तत्रैव सङ्कलना आहत्य या कृता, तत्र स्वं सुप्सु नवषड्भादौ षट्के स्युस्त्रीणि जश्शसोः चत्वारि शेषे दशके रूपाणि इति विभावया इति तत्र अन्यः च श्लोकः सङ्कलनपरकः यः वर्तते तस्य कथम् उदाहरणानि सम्भवन्ति इति अस्माभिः पठ्यमानम् अस्ति। तत्र अस्माभिः प्रथमविभक्तित्रयस्य रूपाणि साधितानि। तत्र मूले उक्तं गाम् अञ्चति इति विग्रहे ऋत्युक्तदृगित्यादिना क्विन्, गतौ नलोपः, अवङ्स्फोटायनस्य इति अवङ्, गवाक गवाग् इति रूपद्वयं, तदनन्तरं सर्वत्र विभाषागोः इति प्रकृतिभावे गो अक् गो अग् इति तत्र रूपद्वयम् इतोपि लभ्यते। ततश्च तत्र पूजायां नस्य कुत्वेन ङः गवाङ् गोङ् गोअङ् इति त्रीणि रूपाणि इतोपि लभ्यन्ते। आहत्य षड्रूपाणि तत्र सुप्रत्यये परतः भवन्ति इति अस्माभिः स्वं सुप्सु नव भवन्ति। तर्हि गवाक् गवाग् इति द्वयं, गोक् गो अक् गो अग् इति रूपद्वयं चत्वारि, पूर्वरूपे गोक् गोग् षट्, पूजायां नस्य कुत्वेन ङः गवाङ् गोङ् गोङ् इति त्रीणि रूपाणि च अन्यानि अपि भवन्ति। आहत्य तदेव नवरूपाणि, एवं खलु प्रथमाविभक्तेः एकवचने भवन्ति इति अस्माभिः तत्र पठितम् एवं किल। आम्, ततः नाम पूजापक्षं गतिपक्षं च आहत्य इमानि रूपाणि। अग्रे उक्तम् अम्यपि एतान्येव नव, नाम अमि परतः अपि इमानि एव नव भवन्ति इति। ततः औङः शि, तर्हि औङि परतः
यतोहि चत्वारि शेषे दशके औ इति भवति, तत्र चत्वारि रूपाणि भवन्ति। तत्र उक्तम् औङः षि भत्वात् अचः इति अल्लोपः गोचि इति एकं रूपं। पूजायां तु गवाञ्चि गो अञ्चि गोञ्चि इति त्रीणि रूपाणि आहत्य चत्वारि रूपाणि औ प्रत्यये परतः भवन्ति। बहुवचने जसि त्रीणि इत्युक्तं खलु, स्युस्त्रीणि जश्चसोः, तत्र उक्तं जश्चसोः षिः, मूले उक्तं जश्चसोः षिः शेः सर्वनामस्थानत्वान्नुं गवाञ्चि गो अञ्चि गोञ्चि, नाम तदेव अवङादेशाभावपक्षे प्रकृतिभावाभावे अवङादेशाभावे च पूर्वरूपे गोञ्चि, एवं त्रीणि रूपाणि गवाञ्चि गो अञ्चि गोञ्चि इति जसि त्रीणि रूपाणि लभ्यन्ते। तत्र टायाम् अपि नाम तत्र चत्वारि रूपाणि भवन्ति। गतिपूजनयोस्त्रीण्येव, नाम गतिपूजनयोः त्रीणि, तत्पूर्व नाम जश्चसोः षि इत्येतदर्थम् उक्तं। गतिपूजनयोः त्रीणि एव रूपाणि भवन्ति। तदनन्तरं तत्र तृतीयाविभक्तेः एकवचने गत्यर्थपक्षे गोचा इति रूपं भवति न लोपे सति। गत्यर्थाभावपक्षे त्रीणि रूपाणि भवन्ति, गवाञ्च गो अञ्च गोञ्च इति। इति तृतीयाविभक्तेः एकवचनं यावत् अस्माभिः अत्र रूपाणां सिद्धिः कृता। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्, नाम अस्माकं क्रमे। तत्र उक्तं शेः सर्वनामेति गत्यर्थकत्वे न लोपे सति शौ उवितजाम् इति नुम्। तस्य नस्य नाम नश्चापदान्तस्य झलि इत्यनुस्वारः परसवर्ण इति भावः। पूजार्थकत्वे तु अलुप्तनकारत्वान् नुम्न, किन्तु स्वाभाविकनकारस्य अनुस्वारः परसवर्ण इति भावः। गतिपूजनयोः शौ अविशिष्टान्येव त्रीणि रूपाणि इत्याह। गतिपूजनयोस्त्रीण्येव इति। गोचा इति गत्यर्थकत्वे लुप्तनकारात् अचः इत्यल्लोपे एकमेव रूपम् इति भावः। पूजार्थत्वे तु अलुप्तनकारत्वात् अचः इत्यल्लोपाभावे अवङि प्रकृतिभावे पूर्वरूपे च त्रीणि रूपाणि इत्याह। गवाञ्च गो अञ्च गोञ्चेति। सम्यक्। इति व्याख्यायाश्च एतावत्पर्यन्तः भागः अस्माभिः गते पाठे स्पृष्टः पठितः वा। अयम् अष्टमः पाठः अस्य प्रकरणस्य सम्पन्नः अभूत्। गतपाठः अधुना तावत् हलन्तनपुंसकलिङ्गप्रकरणस्यास्य अस्माकं क्रमे नवमः पाठः आरब्धो भवति। नवमे अस्मिन् पाठे तदेव तृतीयाविभक्तेः बहुवचनतः आरभ्य अस्माभिः रूपाणि साधनीयानि। श्लोकः स्मर्तव्यः, नाम द्वितीयश्लोके या परिगणना उक्ता सा स्मर्तव्या, सा न विस्मर्तव्या। का परिगणना उक्ता इति चेत् षड्भादौ षट्के इति। तर्हि इदानीं भकारादि प्रत्ययः यः परतः वर्तते तस्मिन् परतः षड् रूपाणि भविष्यन्ति। तेषु भ्यां प्रथमः अस्ति। कथयति व्याख्याता, भ्यामि गत्यर्थकत्वे न लोपे सति, एवं खलु। गो अञ्च भ्यां नकारस्य लोपः केन? अनिदितां हरबुधायाः ङिति।
गत्यर्थ न लोपे सति का स्थितिः जाता? गो अच् चस्य जस्त्वे, एवं खलु। चकारः यः वर्तते तस्य स्थाने जस्त्वं भवति। गकारः आगच्छति कुत्वे, एवं खलु। वस्तुतः कुत्वं पूर्वं वक्तव्यम् इति खलु। जस्य कुत्वे गो अक् भ्यां तदनन्तरं जष्ट्वे इति वक्तव्यं जलाञ्जषन्ते। गो अग् भ्याम्, अतः इदं विपरीतम् अभूत् इति चिन्तयामि अहं। यतोहि लक्ष्यं किम् अस्ति? लक्ष्यं जष्ट्वयुक्तम् अपेक्षितं वर्तते, वा न वा? अथवा जष्ट्वम् आदौ कुर्मः यदि चकारस्य, तर्हि पश्यामः केन कर्तव्यं। स्वादिष्व सर्वनामस्थाने गो अच् इत्येतस्य पदान्तत्वं भवति, पदत्वं भवति। कुतः? स्वादिष्व सर्वनामस्थाने इत्यनेन, एवं खलु। अतः तत्र झलां जशः इति खलु उच्यते। झल् प्रत्याहारे तत्र चकारः अन्तर्भवति, तस्य स्थाने जश् जबगडद ग, एवं खलु। तस्य स्थाने गकारः आगतः चेत् तदनन्तरम् अस्य गकारस्य कुत्वं कर्तव्यं। किं प्रयोजनं? सः तु गकारः आदौ एव वर्तते, वा न वा? अपि च कुत्वमत्र केन वक्तव्यम् इति चेत् चोः कुः इत्यनेनैव खलु वक्तव्यं। चोः कुः इति क्व? नाम अष्टमाध्यायस्य द्वितीयपादस्य 30तमं सूत्रं। जष्ट्वं झलान् जशोन्ते इति क्व? अष्टमाध्यायस्य द्वितीयपादस्य 39 सूत्रं। परतः झलां जशोन्ते इत्येव वर्तते। पूर्वशास्त्रं च चोः कुः इत्येव वर्तते। अतः झलान् जशोन्ते इत्यस्य असिद्धत्वात् आदौ प्रवृत्तिः न भवेत्, आदौ कुत्वमेव भवेत्। अतः व्याख्यात्रा जष्ट्वे कुत्वे इति यदुक्तं तच्चिन्तनीयं। वस्तुतः कुत्वे जष्ट्वे इति वक्तव्यं। वागीश इत्यादिषु अस्माभिः अयमेव क्रमः खलु आश्रितः। अतः तत् कुत्वे इति पदं पृष्ठे स्थापनीयं, जष्ट्वे इति पदम् अग्रे स्थापनीयम्। अस्तु, तर्हि का स्थितिः जाता? गो अग् भ्याम्। अग्रे कथयति, अवङ् सन्धिपूर्वरूपैः त्रीणि रूपाणि। मूले पश्यामः। प्रथमं गवाग्भ्याम् इति रूपं दत्तमस्ति खलु। तत्र गो अग्भ्याम् इत्यवस्थायां गो इत्यत्र यः ओकारः तस्य स्थाने अमङादेशः भवति, एवं खलु। गव अग्भ्यां, गव अग् इति सवर्णदीर्घः, गवाग्भ्याम् इति रूपम् एकं लभ्यते। सन्धि, अवङ् सन्धिपूर्वरूपैः इति कथयति। अवङसन्धि, अवङ् सन्धि इति नास्ति, अवङसन्धि। अवङ् असन्धि, असन्धि अर्थात् प्रकृतिभावः। तर्हि सर्वत्र विभाषा गोः इत्यनेन यस्मिन् पक्षे प्रकृतिभावः, तस्मिन् पक्षे गो अग्भ्याम् इति द्वितीयं रूपं। सम्यक्। प्रकृतिभावः अपि यस्मिन् पक्षे न भवति, अवङादेशोऽपि यस्मिन् पक्षे न भवति, तस्मिन् पक्षे पूर्वरूपम् एङः पदान्तादति। अतः गोग्भ्याम् इति त्रीणि रूपाणि भवन्ति इति गत्यर्थकत्वे, गत्यर्थकत्वपक्षे सम्यक् कथयति। पूजार्थे तु न लोपाभावात्, नाम नकारस्य लोपः न भवति इति कृत्वा चकारस्य संयोगान्तलोपे, एवं खलु, का स्थितिः जायते? गो अन् भ्याम्।
कथयति नकारस्य क्विन् प्रत्ययस्य कुः इति कुत्वेन ङकारे खलु क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वेन ङकारः आगच्छति। गो अङ् भ्यां कथयति अवङसन्धिपूर्वरूपैः त्रीणि रूपाणि एवं खलु। तर्हि तत्र तदेव इति अभिप्रेत्य आह गवाग् भ्याम् इत्यादिना। तत्र मूले पश्यन्तु गवाङ्भ्याम् इति अवङादेशपक्षे रूपम् अपि च प्रकृते न लोपः न भवति इति कृत्वा चकारस्य लोपः जातः वर्तते। न इत्यस्य कुत्वेन नाम क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वेन अनुनासिकः ङकारः एव अत्र लब्धो भवति। प्रकृतिभावपक्षे नाम असन्धिपक्षे गो अङ्भ्यां ततश्च पूर्वरूपे सति गोङ्भ्याम् इति त्रीणि रूपाणि। सम्यक्। तर्हि षड्भादौ षट्के इति खलु पूर्वमुक्तम्। अतः भ्यामि भकारादौ भ्यामि परतः षट् इमानि रूपाणि सिद्धानि। सम्यक्। अग्रे कथयति व्याख्याता इत्यादीति। अतः इमानि यानि षड् रूपाणि साधितानि तानि वयं बुद्धौ स्थापयेम। इत्यादीति तत्र बहुवचने अपि षडेव रूपाणि भविष्यन्ति इति भावः। गत्यर्थकत्वे न लोपपक्षे त्रीणि यथा भ्यामि परतः साधितानि। पूजार्थे न लोपाभावपक्षे त्रीणि रूपाणि यथा भ्यामि परतः साधितानि। अतः भिसि परतः अपि षड् रूपाणि कानि तानि व्याख्यात्र उच्यमानानि सन्ति। पश्यन्तु गवाग्भिः गोग्भिः गोग्भिः केवलस्य प्रत्ययस्य भेदः अस्ति। द्विवचने भ्यामासीत् तत्र भिस् अस्ति। अन्या सर्वापि प्रक्रिया पूर्ववदेव अस्ति। सम्यक्। अग्रे नाम तदेव न लोपाभावपक्षे गवाङ्भिः गो अङ्भिः गोङ्भिः। सम्यक्। इति भिसि परतः षट् रूपाणि जातानि। चतुर्थी विभक्तेः एकवचने कथयति गोचे नाम यथा गोचा इति खलु साधितं तद्वत् गोचे इति रूपम्। एवं खलु। तत्र चत्वारि शेषे दशके अयम् ए अपि शेषे दशके अन्तर्भवति। अतः तत्रापि चत्वारि रूपाणि एव। सम्यक्। तदेव तत्र गत्यर्थपक्षे लुप्तनकारत्वात् अचः इत्यल्लोपे नाम अचः इत्यनेन अकारस्य लोपे एकमेव रूपं यथा गोचा इति साधितं तद्वद् गोचे इत्यत्र केवलस्य प्रत्ययस्य भेदः वर्तते। अन्यः कोऽपि भेदः नास्ति। अन्या प्रक्रिया गोचा इति वदेव। न लोपाभावपक्षे तदेव नाम पूजार्थत्वे न लोपाभावः भवति खलु। तत्र अलुप्तनकारत्वात् अचः इति अल्लोपाभावे अवङि प्रकृतिरूपे पूर्वरूपे च त्रीणि रूपाणि यथा अस्माभिः तृतीया एकवचने लब्धानि तद्वद् अत्रापि त्रीणि रूपाणि भविष्यन्ति। अतः आहत्य चत्वारि रूपाणि अत्र भविष्यन्ति। गोचे गवाञ्चे गो अञ्चे गोञ्चे इति। सम्यक्। ततः तत्र भ्यामि भ्यसि च प्राग्वत् षड् रूपाणि इति। यथा पूर्वमस्माभिः भ्यामि भिसि च षड् रूपाणि साधितानि खलु तद्वद् भ्यामि भ्यसि च पूर्वदेव षड् रूपाणि भवन्ति। तर्हि भ्यामि परतः गवाग्भ्यां गोअग्भ्यां गोग्भ्याम् इति गत्यर्थकपक्षे। पूजापक्षे गवाङ्भ्यां गो अङ्भ्यां गोङ्भ्याम् इति पूजार्थपक्षे यथा रूपाणि साधितानि तद्वद् अत्रापि। तर्हि भ्यसि परतः कथं गवाग्भ्यः गो अग्भ्यः गोग्भ्यः गवाङ्भ्यः गो अङ्भ्यः गोङ्भ्यः एवं
भ्यसि परतः रूपाणि। ङसौ कथयति, नाम ङसौ अपि तदेव, यथा तृतीयाविभक्तेः एकवचने चत्वारि रूपाणि साधितानि, तत्र नलोपपक्षे एकमेव रूपं गोचः, ङसि इत्यस्य अस् इति अवशिष्यते, अतः गोचः तावदेव। नलोपाभावपक्षे त्रीणि रूपाणि गवाञ्चः, गोञ्चः, गोञ्चः आहत्य चत्वारि रूपाणि वर्तन्ते। व्याख्यात्रा सरलतायै परिगणनं कृतमेव वर्तते। गोचः, गवाञ्चः, गोञ्चः, गोञ्चः। सम्यक्। अग्रे कथयति भ्यामिभ्यसि च प्राग्वत् इति। भ्यामिभ्यसि यथा पूर्वं तद्वत्। कथं? पुनः वदामः। गवाग्भ्यां, गो अग्भ्यां, गोग्भ्यां, गवाङ्भ्यां, गो अङ्भ्यां, गोङ्भ्यां भ्यसि, गवाग्भ्यः, गो अग्भ्यः, गोग्भ्यः, गवाङ्भ्यः, गो अङ्भ्यः, गोङ्भ्यः इति पूर्वत् षड्रूपाणि भादौ षड्भादौ षट्के इति पूर्वम् उक्तत्वात्। एवं खलु? ङसि नाम ङसौ पूर्वं साधितानि खलु, अधुना ङसि। ङसौ अर्थात् ङसि इति प्रत्यये परतः। अधुना ङसि नाम षष्ठीविभक्तेः एकवचने अपि तदेव, नाम तृतीयाविभक्तेः एकवचनवदेव अत्रापि रूपाणि भवन्ति। तत्र गत्यर्थकत्वपक्षे न लोपे सति अचः इत्यनेन अलोपे च सति गोचः इति रूपं, नाम गोचस् इति भवति, अस् प्रत्ययः तत्र भवति, सस्य ऋत्वविसर्गे सति गोचः इति सिद्ध्यति। न लोपः यस्मिन् पक्षे न भवति तस्मिन् पक्षे गवाञ्चः, गो अञ्चः, गोञ्चः इति अन्यानि च इमानि रूपाणि भवन्ति। सम्यक्। ततः ओसि परतः अपि त्रीणि चत्वारि एव रूपाणि। कुतः? यतोहि तदेव चत्वारि शेषे दशके, शेषे दशके अयम् ओस् अपि अन्तर्भवति इति कृत्वा तत्रापि नलोपपक्षे नाम गत्यर्थकत्वात् नलोपपक्षे तत्र अचः इत्यनेन अ इत्यस्य लोपः भवति। गोच्, ओस्, गोचोस् सस्य ऋत्वविसर्गे सति गोचोः इति रूपं भवति। नलोपाभावपक्षे तु तदेव चकारस्य तत्र चकारस्यापि श्रवणं भवति। एवं खलु? भत्वम् अस्ति, चकारस्य लोपः न भवति। अतः गवाञ्च नाम अवङादेशपक्षे गवाञ्चोः, प्रकृतिभावपक्षे गो अञ्चोः, पूर्वरूपपक्षे गोञ्चोः इति चत्वारि रूपाणि आहत्य भवन्ति। आमि परतः अपि सैव स्थितिः, यतोहि तत्र शेषे दशके अयम् आमपि अन्तर्भवति। एवं किल? अतः गत्यर्थकत्वात् नलोपपक्षे गोचां, यतोहि अच् इत्यस्य अकारस्य लोपः भवति। नलोपाभावपक्षे गवाञ्चाम् इति अवङादेशे, गो अञ्चाम् इति प्रकृतिभावे, गोञ्चाम् इति च पूर्वरूपे चत्वारि रूपाणि भवन्ति। एवमेव सप्तमी विभक्तेः एकवचने अपि चत्वारि रूपाणि एव। तत्र गत्यर्थकत्वात् नलोपे सति अचः इत्यनेन अलोपे च सति गोचि, एवं खलु इति रूपम्। नलोपाभावपक्षे गवाञ्च गवाञ्चि नाम अवङादेशे सति प्रकृतिभावत्वेन गो अञ्चि, पूर्वरूपत्वेन च गोञ्चि इति आहत्य चत्वारि इमानि रूपाणि अत्र भवन्ति। ओसि प्राग्वदेव। कथं?
यथा षष्ठीद्विवचने साधितानि गोचां गवाञ्चां गो अञ्चां गोञ्चां। सम्यक्। सुपि त्विति, सुपि मूले कथयति खलु। सुपि नवरूपाणि अवधानं कर्तव्यं। श्लोके किमुक्तं, स्वं सुप्सु नव इति। सुपि नवरूपाणि भवन्ति, तदेव कथयति। यथा अस्माभिः सुप् प्रत्यये परतः नव साधितानि खलु, तद्वत् अत्रापि इति भावः। तानि कथं न तद्वत् न अत्र कश्चन भेदः अस्ति, पश्यामः। नाम नवरूपाणां सङ्कलने कश्चन भेदः अस्ति प्रायः, पश्यामः। कथयति पूजार्थत्वे नलोपनिषेधात् चकारस्य संयोगान्तलोपे नकारस्य कुञ् प्रत्ययस्य कुः इति ङकारः। एवं खलु। तस्य कुत्वेन ङकारः भवति। अतः का स्थितिः जायते, गो अङ् सु। एवं खलु। चकारः लुप्तः, नकारस्य ङकारः, गो अङ् सु। एवं किल। ततः कथयति ततश्च अवङ् असन्धिपूर्वरूपैः त्रयाणां रूपाणां ङकारान्तानां कुगागमः इत्यर्थः। मूले उक्तं खलु। सुपि तु ङान्तानां पक्षे णोः कुक्टुक्षरी इति कुक्। एवं खलु। अथ गवाङ् क सु आदेशप्रत्ययोः इत्यनेन षत्वं भवति, गवाङ् क्षु। अतः अवङादेशपक्षे गवाङ्क्षु, प्रकृतिभावपक्षे गो अङ्क्षु, पूर्वरूपपक्षे च गोङ्क्षु। सम्यक्। इति त्रीणि रूपाणि लब्धानि। कुगभावे तु नाम गणोः कुक्टुक्षरी इत्यनेन विकल्पेन विधीयते खलु। कथयति कुगभावे तु गोङ्क्षु गवाङ्क्षु मूले अपि प्रदत्तं वर्तते खलु, पश्यन्तु। गवाङ्क्षु। ततश्च प्रकृतिभावे गो अङ्क्षु, व्याख्यात्रापि इदं रूपं दत्तमस्ति, मूलेपि अस्ति। अग्रे पूर्वरूपे गोङ्क्षु, व्याख्यात्रापि गोङ्क्षु इति त्रीणि रूपाणि सुगमत्वात् नोक्तानि इति कथयति। परन्तु तथा नास्ति, मूले उक्तानि सन्ति इमानि अपि। कदाचित् व्याख्यातुः पुरतः तादृशः पाठः स्यात् यत्र मूले इमानि रूपाणि न स्युः। अन्यथा मूले तु वयम् इमानि पश्यन्तः एव स्मः। अत्र सम्पादकः कथयति पादटिप्पण्यां फुट्नोट् मध्ये, यदि मोतिलाल् बनारसीदास् प्रकाशनं भवतां हस्ते अस्ति तदा द्रष्टुं शक्यते। अतः एतेन इदं प्रतीयते यदनेन टीका कृता मूलपुस्तके सुपि नवरूपाणि न दृष्टानि। परमिदानीं मुद्रितपुस्तकेषु मूले नवानां रूपाणां पाठः सर्वत्र दृश्यते इति अस्माभिरपि मूले तथैव पाठः स्वीकृतः, पुस्तके चापि तथैव। परन्तु भवितुमपि अर्हति, नाम काचित् मातृका अथवा मातृका नाम तद् मेन्स्क्रिप्ट् आफ् सिद्धान्तकौमुदी, अस्य टीकाकर्तुः पुरतः तथा स्यात् यत्र मूले इमानि रूपाणि नापि स्युः। एवं खलु। स्युः चेदपि सः न दृष्टवान् इत्यपि भवितुम् अर्हति, न दृष्टवान् इति भवितुं नार्हति, परन्तु मूले उक्तानि सन्ति। तर्हि आहत्य कति रूपाणि जातानि एतावता? षट्। एवं खलु। कुगपक्षे षट्, नाम तत्रापि नकारलोपः यस्मिन् पक्षे न भवति, नाञ्चेः पूजायाम् इत्यस्य प्रवृत्त्या
तत्र नकारस्य कुन्प्रत्ययसमूह इत्यनेन ङकारः ततः तस्य ङकारस्य कुक्टुक्षरि इत्यनेन कुगागमे सति षड् नाम कुगागमविकल्पे सति षड्रूपाणि लब्धानि वर्तन्ते एवं किल। गतौ तु न लोपे इति कथयति, नाम यत्र गत्यर्थः स्वीक्रियते तत्र न लोपे सति नाम नकारस्य लोपे सति एवं किल। तत्र कथयति चस्य कुत्वेन ककारे, अधुना सम्यक् कथयति, नाम गो अच् चस्य ककारे अवङ् सन्धि अवङ सन्धि नाम अवङ् असन्धिपूर्वरूपैः त्रीणि रूपाणि दर्शयति। तत्र नाम न लोपः जातः, ततश्च अचः इति तु न प्रवर्तते। कुतः? यतोहि तदर्थं भत्वमपेक्षितं, प्रकृते च भत्वं नास्ति। सम्यक् एवं किल। अतः अकारः तथैव स्थास्यति। अतः गवाक्षु इति एकं रूपं। मानवः कुत्वेन, तदेव कुत्वेन ककारे चकारस्य कुत्वं भवति गवाक् सु, आदेशप्रत्ययोः सु इत्यस्य सकारस्य षत्वं गवाक्षु। प्रकृतिभावपक्षे गो अक्षु एवं मानवः। ततश्च तत्र पूर्वरूपपक्षे गोक्ष्विति इति त्रीणि रूपाणि इतोपि अतिरिक्तानि उक्तानि, नाम नलोपपक्षे इमानि रूपाणि गवाक्षु गो अक्षु गोक्षु इति आहत्य षड्रूपाणि नवरूपाणि अत्र सन्ति। सम्यक्। ततः मूले च इमानि दत्तानि। एकवारं पुनः पठामः। गवांक्षु गो अंक्षु गोंक्षु गवांक्षु गो गवांशु गोंक्षु गोंक्षु गवाक्षु गो अक्षु गोक्षु एवं रीत्या। सम्यक्। ततः अग्रे तथा च सुपि नवरूपाणि व्याख्याता कथयति, नाम सुपि आहत्य नवरूपाणि भवन्ति इति भावः। तर्हि एतावता वस्तुतः अस्माभिः इमानि अत्र नवोत्तरशतं रूपाणि साधितानि, नाम पूर्वं या सङ्कलना कृता तस्याः सङ्कलनायाः आधारेण। वस्तुतः सम्बोधनमपि योजयामः यदि, तर्हि इतोपि नवरूपाणि वृद्धानि भवन्ति मानव। परन्तु सापि प्रथमा नाम सम्बोधनमपि प्रथमा विशेषः एव इति कृत्वा अतिरिक्ततया परिगणना न कृता। सम्यक्। यद्यपि तत्रापि हेगवाङ् इत्यादीनि रूपाणि भविष्यन्त्येव। हेगवाङ् हेगवाञ्चि हेगवाञ्चि हेगोअङ् हेगोअञ्चि हेगोअञ्चि हेगोङ् हे गोञ्चि हेगोञ्चि एवं रीत्या नवरूपाणि तत्रापि भवेयुरेव। एवं खलु। अस्तु, तर्हि अग्रे कश्चन विशेषः इतोपि वर्तते। कश्चन न, अत्र इतोपि बहवः विशेषाः वर्तन्ते। क्रमशः ते विशेषाः सन्ति अस्माभिः पठनीयाः। तत्र कथयति व्याख्याता, अग्रिमविचारे अस्मान् प्रवेशयति। कथयति नन्वेषां मध्ये ककारवत्सु षड्रूपेषु चयोः द्वितीयाः इति ककारस्य खकारपक्षे षड्रूपाणि सखकाराणि अधिकानि स्युः इत्याशङ्क्य निराकरोति।
मानव यतोहि तत्र इदमुक्तं खलु नाम कुगागमः कृतः खलु कुगागमानन्तरं तस्य ककारस्य चयो द्वितीया शरिपौष्करसादेरिति वाच्यम् एवम् अस्ति खलु तेन तस्य ककारस्य स्थाने खकारोऽपि खलु भवेत् मानव तर्हि खकारयुक्तानि रूपाणि अपि तत्र गवाङ्खषु गो अङ्क्षु गोङ्क्षु क्षु खश षत्वं भविष्यत्येव यतोहि खकारः अपि कवर्गे अन्तर्भवति अतः आदेशप्रत्यययोः इत्यनेन षत्वं तु भविष्यत्येव अतः षड्रूपाणि अधिकानि भवन्ति खलु तदेव कथितवान् एतावत् अधिकानि स्युः इति आशङ्क्य निराकरोति नाम एतादृशीम् आशङ्काम् उपस्थाप्य निराकरणं करोति न चेहेति मूले पश्यामः किमुक्तं न च इह चयो द्वितीया शरिपौष्करसादेरिति वाच्यम् इति पक्षे नाम वार्तिकं खलु पौष्करसादिराचार्यस्य मते एवं रीत्या चयः द्वितीयाः तत्तदवर्गीयाः भवन्ति इति सन्धिप्रकरणे अस्माभिः पठितं खलु मानव अतः तथा न वाच्यं चयोद्वितीया इति पक्षे ककारस्य खकारेण षण्णामाधिक्यं शङ्क्यं नाम नैव शङ्क्यं कुतः चर्त्वस्य असिद्धत्वात् इति गणोः कुक्टुक्षरी इत्यत्र खलु पठितं किम् इदं वार्तिकम् एवं खलु प्रकृते च चर्त्वम् अस्माभिः कृतं वर्तते तत्र सुप्रत्ययपरतः नाम ङकारस्य स्थाने तत्र कथं प्रक्रिया आसीत् गो न नकारः अवशिष्यते नकारस्य कुन् प्रत्ययस्य कु इत्यनेन कुत्वं खलु विहितं तर्हि तत्र समग्रापि प्रक्रिया कथं सप्तम्यां सा प्रक्रिया आदौ ज्ञातव्या नाम कथं चर्त्वं लभ्यते इति कथयति व्याख्यातारं पश्यन्तु चर्त्वस्य इति कथयति गतौ न लोपे सति अर्थात् नकारस्य लोपः भवति खलु चकारस्य कुत्वे परन्तु कुगागमः कुगागमस्तत्र न लोपाभावेऽपि तथैव खलु स्थितः तत्र किमुक्तं गतौ तु न लोपे इत्यत्र पश्यन्तु व्याख्यानं गतौ तु न लोपे सति चस्य कुत्वेन ककारे अवङसन्धिपूर्वरूपैः त्रीणि रूपाणि दर्शयति गवाक्षु इति न लोपे सति चस्य कुत्वेन ककार नाम चकारस्य कुत्वेन ककारः भवति अतः तत्र ककारे सति नाम सः ककारः कुत्वद्वारा खलु लब्धः खलु तर्हि तदेव कथयन्नस्ति गतौ न लोपे सति व्याख्यातारम् इदानीम् अग्रे पश्यामः चर्त्वस्येति इत्यतः नाम अयं यः विचारः आरब्धः वर्तते उपरि नाम न चेह द्वितीया शरिपौष्करसादेरित्वाच्यमिति पक्षे ककारस्य खकारेण षण्णामाधिक्यं शङ्क्यं चर्त्वस्य असिद्धत्वात् इत्युच्यते परन्तु अत्र अवधानं कर्तव्यं द्वितीया शरिपौष्करसादेरिति वाच्यम् इत्यस्य वार्तिकस्य प्रवृत्तिः अस्माभिः क्व शङ्क्यमाना वर्तते नाम यत्र कुगागमः जातः वर्तते तत्र खलु शङ्क्यमाना वर्तते
वानवः गत्यर्थपक्षे कुगागमः जातः वर्तते वा? प्रायः न। गणोः कुक्टुकुशरी, यतोहि तत्र नकारः एव लुप्तः वर्तते, एवं किल? नकारः लुप्तश्चेत् तत्र अच् इति अवशिष्यते। अच् इति चकारस्य कुत्वं भवति, ककारस्य च तत्र तद् ककारात् परतः स इत्यस्य षकारः भवति। गवाक्षु गो अक्षु गोक्षु इति गत्यर्थपक्षे त्रीणि रूपाणि साधितानि खलु। अतः यत्र तु अस्माभिः तत्र न लोपः न विहितः, तत्र तु चकारस्य संयोगान्तत्वात् लोपः भवति। यः नकारः वर्तते तस्य क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वं भवति, नकारः आगच्छति, तस्य गणोः कुक्टुकुशरी इत्यनेन कुगागमः भवति। गवाङ्क्षु इत्यादीनि रूपाणि भवन्ति। कुगागमाभावपक्षे गवाङ्क्षु इति रूपं भवति। तर्हि न च इह द्वितीया, नाम मूले या पङ्क्तिः अस्ति, न च इह चयोः द्वितीया शरीपौष्करसादरितवाच्यमिति पक्षे ककारस्य खकारेण षण्णामाधिक्यं, तर्हि अयं विषयः नलोपाभावपक्षे खलु सम्बध्यते वा न वा? एतस्य विषयस्य सम्बन्धः नलोपाभावपक्षे खलु वर्तते। तर्हि व्याख्यात्रा इतः अग्रे उच्यमानं विवरणं चर्त्वस्येति, अथवा मूले उक्तं च यत् समाधानं तत् समाधानं नलोपाभावपक्षे उच्यमानं वर्तते वा नलोपपक्षे उच्यमानं वर्तते वा इति चेत् पश्यामः। वस्तुतः यथा आरम्भं कुर्वन् अस्ति तत्र तु नलोपपक्षे एव साक्षात् कथयन् अस्ति। कथयति गतौ नलोपे सति, पठामः। गतौ न लोपे सति, नाम गत्यर्थकत्वे सति न लोपः भवति अनिदिताम् इत्यनेन। सम्यक् का स्थितिः तदेव। गो अच् सु चकारस्य कुत्वे चोः कुः, एवं खलु? पदान्तत्वाद् वा झल्परकत्वाद् वा, यतोहि पदान्ते झलि चोः कुः इत्यस्य प्रवृत्तिः भवति। पदान्तत्वं स्वादिष्व सर्वनामस्थाने इति पुरस्कृत्य अस्ति एव। सम्यक्। कुत्वे गो अक् सु कथयति, तस्य जष्ट्वेन गकारे, एवं खलु? गो अग् सु, तस्य खरिचेति चर्त्वेन ककारे, गो अक् सु। गवाक्षु गो अक्षु गोक्षु इति त्रीणि रूपाणि इति स्थितिः। इति इमानि त्रीणि रूपाणि भवन्ति, एवं खलु? आम्, अस्तु। तत्र चयोः द्वितीया इति शास्त्रदृष्ट्या, एवं किल? आं, तत्रैव अयं विचारः क्रियमाणः वर्तते। चयो द्वितीया शरीपौष्करसादेरिति वाच्यं। सम्यगेव कथयति। तत्र चयोः द्वितीयाः शरीपौष्करसादेरिति वाच्यं कथयति इति शास्त्रदृष्ट्या चर्त्वशास्त्रस्य असिद्धत्वात्, एवं खलु? ककारो नास्त्येव। अस्माभिः ककारः कस्य स्थाने आनीतः? गकारस्य स्थाने। परन्तु चर्त्वं चयोः द्वितीया शरीपौष्करसादेरिति इति दृष्ट्या असिद्धं वर्तते। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वं। वार्तिकानां स्थानं च तदेव निश्चीयते, यत् सूत्रे तद्वार्तिकं पठितं वर्तते। गणोः कुक्टुकुशरी इत्यत्र इदं वार्तिकं यदि पठितं तर्हि त्रिपाद्यां गणोः कुक्टुकुशरी इत्यस्य सूत्रस्य दृष्टौ तत्र चर्त्वं खरिच इति असिद्धं भवति। एवमेव किल? तत्र गणोः कुक्टुकुशरी अष्टमाध्यायस्य तृतीयपादस्य 28तमं सूत्रं भवति। खरिच इति तु सूत्रं चतुर्थे पादे
अष्टमाध्यायस्य चतुर्थे पादे पञ्चपञ्चाशत् सूत्रं भवति। अतः पूर्वं प्रति परशास्त्रस्य असिद्धत्वम्। अतः णोः कुक्टुकुषरि इत्यत्र पठितं यद् वार्तिकं तस्य वार्तिकस्यापि तदेव स्थानं यद् णोः कुक्टुकुषरि इत्यस्य सूत्रस्य वर्तते। अतः तद्दृष्टौ प्रकृते चर्त्वकारणात् लब्धः यः ककारः सः नास्ति एव, गकारः वर्तते। तथा चेत् प्रथमः वर्णः एव न लभ्यते तर्हि द्वितीयवर्णत्वेन विधानं कथं वा कर्तुं शक्यते? तदेव कथयति। किन्तु गकारः एव अस्ति, तस्य चैत्वाभावात्। नाम तस्य सः गकारः तु चै प्रत्याहारे नान्तर्भवति खलु। चयो द्वितीयाः इति न भवन्ति इत्यर्थः। अतः चयोः द्वितीया शरिपौष्करसादेरिति वाच्यमिति तत्र न भवति इति कथयति। तथा च गतौ त्रयाणाम् आधिक्यं निरस्तम्। आम्, गत्यर्थपक्षे एव अयं विचारः अस्ति। मया चिन्तितम् आदौ यत् पूजार्थपक्षे यत्र नलोपाभावः भवति नाञ्चेः पूजायां तस्मिन् विषये इदम् उच्यमानम् अस्ति वा? न, गत्यर्थपक्षे एव इदम् एतावता उच्यते। एवं खलु, चर्त्वस्य असिद्धत्वात् इति। अत्र कुकः सम्बन्धः नास्ति। अधुना कुक् पक्षे उच्यमानं वर्तते। व्याख्याता कथयति पूजायां तु कुक् पक्षे, पूजार्थे अस्माभिः णोः कुक्टुकुषरि इत्यनेन कुगागमः पठितः खलु। कथयति गवांशु गोवंशु गोंशु इति त्रीणि रूपाणि साधितानि किल। कथयति इति त्रिषु ककारस्य द्वितीये सति ककारः यः वर्तते तस्य स्थाने तस्य तद्वितीयः कः खकारः। एवं खलु, खकारवतां त्रयाणाम् आधिक्यम् इष्टम् एव। नाम तत्र तु असिद्धत्वादिविचारः नास्ति। एवं खलु, तत्रैव वार्तिकमिदं पठ्यते। अतः तेन तत्र ककारस्य स्थाने ख इति वर्णः द्वितीयः, यतोहि ककारः चै प्रत्याहारे अन्तर्भवति, तस्य द्वितीयः वर्णः अत्र इष्ट एव। कथयति तथा चेत् त्रीणि रूपाणि अधिकानि भवन्ति खलु। इति सत्यं भवन्ति एव इति आह। किमाह? कुक्पक्षे द्विती मूले पश्यन्तु। कुक्पक्षे तु तस्य असिद्धत्वात् जष्ट्वाभावे पक्षे चयः द्वितीयादेशाः त्रीणि रूपाणि वर्धन्ते एव। द्वितीयादेशात् त्रीणि रूपाणि वर्धन्ते एव। नाम कुक् पक्षे तु तस्य असिद्धत्वात् वा न वा? तस्य असिद्धत्वात् नाम कस्य असिद्धत्वात्? एवं खलु। कुगागमः यस्मिन् पक्षे भवति तत्र कुगागमविधायकं यत् सूत्रं वर्तते तस्य असिद्धत्वात् जष्टुं न प्रवर्तते। एवं सम्यक्। कुक्पक्षे तु तस्य असिद्धत्वात् जष्ट्वाभावे वा न वा? यतोहि कुगागमः यः अस्ति सः असिद्धः, अतः जष्टुं न भवति। तस्य ककारस्य स्थाने गकारः न भवति। जष्ट्वं तत्र निवर्तते। एवं खलु। तत्र अनयोः स्थितिः पुनः एकवारं द्रष्टव्या किञ्चित्। नाम णोः कुक्टुक्षरी इति सूत्रम् अष्टमाध्यायस्य तृतीयपादस्य 28तमं सूत्रम्। तत्र झलान् जषोन्ते एवं खलु इति अष्टमाध्यायस्य द्वितीयपादस्य तत्र ऊनचत्वारिंशं सूत्रं द्वितीयपादे भवति। सम्यक्।
गणो कुक्कुटुकशरी इति को उक्तं तृतीयपादे वर्तते। तर्हि त्रिपाद्यां पूर्वं शास्त्रं किम् अस्ति? जलाञ्जशोऽन्ते। गणो कुक्कुटुकशरी इति परशास्त्रं वर्तते, अतः पूर्वं प्रति परशास्त्रस्य असिद्धत्वं भवति। तर्हि कुगागमः एव नास्ति जष्टुविधायकशास्त्रे, तर्हि जष्टुं केन कर्तव्यम् इति चेत् तत्र ककारः अस्ति एव इति भावः। तदेव कथितवान्। कुकपक्षे तु तस्य नाम कस्य? कुकः असिद्धत्वात्, नाम असिद्धत्वं भवति कस्य दृष्टौ? जस्तुदृष्टौ। जस्त्वाभावे नाम जस्तुर्न भवति इति कृत्वा पक्षे चयः द्वितीयादेशात्, एवं खलु? नाम चै नाम ककारः यः चैरूपः वर्तते तस्य द्वितीयादेशात् नाम तस्य स्थाने खकारादेशः भवति। त्रीणि रूपाणि वर्धन्ते एव, नाम त्रीणि रूपाणि अत्र अधिकानि भवन्त्येव, एवं खलु कथयति व्याख्याता। अत्र कथयति न चैवं सति नवाधिकशतमिति विरोधः शङ्क्यः, एवं खलु। नाम नवाधिकशतं न भवन्ति इति अधुना तु आहत्य अत्र रूपाणि 12,000 सम्पन्नानि, एवं खलु। तर्हि 9,000 रूपाणि भवन्ति इति यत् पूर्वमुक्तं तस्य विरोधः नात्र शङ्क्यः। कुतः न शङ्क्यः इति कथयति 9,000 इति सूत्रकारस्य मतम् इत्यर्थात्। त्रीणि रूपाणि यानि अधिकानि जायमानानि वर्तन्ते तानि तु वार्तिकद्वारा खलु भवन्ति। चयोः द्वितीया शरिपौष्करसादेरिति वाच्यम्, एवं खलु। वार्तिकं तु सूत्रकारस्य वचनं न, तत्तु वार्तिककारस्य वचनम्। अतः वार्तिककारस्य मते त्रीणि रूपाणि अत्र इतोपि अधिकानि वर्धन्ते। सूत्रकारस्य मते तथा नास्ति भोः, सम्यक् इति उच्यते। अस्माभिः यावन्ति अपि 9,100 रूपाणि साधितानि तानि तत्र नाम तत्र सर्वत्र सूत्राणामेव प्रयोगः कृतः। वार्तिकस्य प्रयोगस्तु अधुना अत्र अन्ते आगत्य क्रियमाणः वर्तते। अतः वार्तिककारस्य मते तथा, सूत्रकारस्य मते तु 9,000 रूपाणि एव। सम्यक्। अस्मदादयः ये वार्तिककारस्यापि मतं स्वीकृत्य पश्यन्ति, अस्माकं कृते तु आहत्य 12,000 रूपाणि भवन्ति, परन्तु सूत्रकारमतं यदि पुरस्कृत्य पश्यामः तदा तु 9,000 रूपाणि एव अत्र भवन्ति इति भावः। सम्यक् इति अत्र कश्चन विशेषः। एवञ्च अस्माभिः 9,000 रूपाणि अत्र साधितानि। सम्यक्। इदानीम् अग्रे कश्चन विशेषः अस्ति। मया कदाचित् पूर्वं संस्कर्ता इति रूपसाधनवेलायाम् उक्तमासीत् यत् अधुना तु अस्माभिः 800 रूपाणि एव साधितानि, नाम संस्कर्ता इत्यत्रापि 800 रूपाणि साधितानि खलु। परन्तु अग्रे वयं 500 ऊर्ध्वं रूपाणि एकस्य एव शब्दस्य साधयिष्यामः। सः समयः अधुना अस्माकं पुरतः उपस्थितः वर्तते। नाम तत्र 9,000 यानि रूपाणि अस्माभिः सद्यः साधितानि, तत्र इतोपि तस्य एव गो अञ्च् इति शब्दस्य अथवा गवाञ्च अथवा गवाच् इति शब्दस्य आहत्य 27,500 रूपाणि लप्स्यन्ते। कति? 5 to 7, 27,500 रूपाणि। अतः सा यात्रा अधुना आरभ्यते। अतः एतावता श्रुतः यः विषयः सर्वोऽपि सः अस्माभिः सुष्ठुतया बुद्धौ स्थापनीयः। यत्र विस्मरणं भवति तत्र पूर्वमागत्य द्रष्टव्यं, तावदेव। परन्तु अवगत्य एव अग्रे गन्तव्यम्। तर्हि व्याख्याता इङ्गितं करोति उह्यमेषाम् इति, नाम अग्रे एकः श्लोकः
दीक्षितेन रचितो वर्तते। तन् श्लोकं वयं पठामः। किमुक्तम्? आदौ श्लोकं सामान्येन पठामः। उह्यमेषां द्विर्वचनानुनासिकविकल्पनात्। उह्यमेषां द्विर्वचना एतावत्पर्यन्तः एकः पादः। सिकविकल्प न उह्यमेषां द्विर्वचना नूनासिकविकल्पनात्। नूनासिकविकल्पनात् इति द्वितीयः पादः। परन्तु अनुनासिक इत्यस्य कश्चन भागः पूर्वं गतः, कश्चन भागः अपरस्मिन् पादे गतः। तद्भवति। अस्तु, अग्रे रूपाण्यश्वाक्षिभूतानि। रूपाण्यश्वाक्षिभूतानि भवन्तीति मनीषिभिः इति इत्यस्ति। सम्यक्। मनीषिभिः ऊह्यम् इत्येवम् अन्वयः वर्तते। कथम् अन्वयः? सामान्येन अन्वयं पश्यामः यदि द्विर्वचनानुनासिकविकल्पनात् रूपाणि अश्वाक्षिभूतानि भवन्ति इति मनीषिभिः ऊह्यं। तत्र येषाम् एवं रीत्या वाक्यारम्भः कर्तव्यः। ऊह्यम् येषाम्। येषाम् इत्युक्तं खलु। येषाम्। येषां केषां नाम यावन्ति रूपाणि एतावता अस्माभिः साधितानि तेषां। सम्यक्। एवं किल? तर्हि तत्र व्याख्यातारमपि पश्यामः। ऊह्यम् येषां प्रदर्शितानां 12,100 इत्यर्थः। आम्, अत्र 9,100 इति न। इदानीं वार्तिककारमतमपि पुरस्कृत्य तत्र ककारस्य स्थाने द्वितीयः वर्णः खकारः यः भवति तमपि स्वीकृत्य, नाम सुपि परतः तत्र 12 रूपाणि भवन्ति इति मतं स्वीकृत्य आहत्य 12,100 रूपाणि भवन्ति इति मतं पुरस्कृत्य, एवं खलु, यानि अस्माभिः साधितानि तेषां रूपाणां, येषाम् अर्थात् प्रदर्शितानां 12,100 रूपाणाम् इत्यर्थः। इदानीं 27,500 इति अर्थः कुतः आयातः इति चेत् अश्वाक्षिभूतानि इति पदात् आयातः। कथमायातः इति अधुना अग्रे व्याख्यायते। व्याख्यात्रा उच्यते विवरणं। कथयति? अश्वाक्षिभूतानीति कथयति? 27,500 इत्यर्थः। एवं खलु? कथम् अयमर्थः कथयति? अश्वशब्दो हि सप्तत्वसङ्ख्यावच्छिन्नलक्षकः। नाम अश्वशब्दः यः वर्तते तेन सप्तसङ्ख्याः, सप्त इति संख्या लक्ष्यते इत्यर्थः। अश्वशब्दो हि सप्तत्वसङ्ख्यावच्छिन्नलक्षकः। नाम सप्तत्वसङ्ख्या युक्तत्वम् अथवा सप्तसङ्ख्यावच्छिन्नत्वम् अथवा सप्तसङ्ख्या बुद्धा भवति, अवगता भवति, येन तादृशः अयम् अश्वशब्दः वर्तते। कुतः? सप्ताश्वा हरितः सूर्यस्य इति दर्शनात्। वेदादौ तत्र सूर्यस्य 7 अश्वाः इत्युच्यन्ते। 7 किरणविशेषाः तस्य। अतः तत्र इति दर्शनात्, नाम एवं रीत्या प्रयोगः तत्र अवलोक्यते, दृश्यते इति। सम्यक्। एवं खलु? एवमेव अक्षिशब्दस्य कः अर्थः, भूतशब्दस्य कः अर्थः इति एतत् सर्वमपि विस्तरेण अस्माकं कृते व्याख्याता अग्रे बोधयिष्यति। तद्वयं तत्र अग्रिमे पाठे एव तत्र द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तनपुंसकलिङ्गप्रकरणस्य अस्य नवमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।